गरलं तरलानलं पुरस्ताज्जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदिनिघ्नौ गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत् सुसुरासुरेषु जाता सुरभिस्तामृषिशून्यधास्त्रिधामन् हयरत्नमभूदथे भरत्नं द्युतरुश्चाप्सरसुरेषु तानि जगदीशभवत्पर तदानीं कमनीया कमला बभूव देवी अमलामवलोक्ययां विलोलः सकलोऽपि बभूव बभूवलोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीम् मणिकुण्डलपीतचेलहारप्रमुखैस्तामम रादयोऽन्वभूषन् वरणस्रज मातभृङ्गनादां दधति साकुचकुम्भमन्दयाना पदशिञ्जितमञ्जूनूपुरा गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृष्य सदैव सर्वरं ये निहिता त्वयि जन दिव्यमाला उरसा तरसा ममानिथैनां भुवनानां जननिमनन्यभावाम् त्वदुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमतदानीं मदयन्ती खलु वारुणी निरागात् तमसः अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे हङ्कराभ्यामखिलार्तिं हरमारुतालयेश श्रीहरये नमः